किमागतम् एवं तद्वा तर्हि एतावता किमागतं तर्हि स त त इत्यादिषु श्रुतिषि इति रूपम् एकदेशविकृतन्यायेन इति दीक्षितेन कौमुदीकृता उक्तं तत्र काचित् अरुचिः प्रदर्शिता शब्दरत्नकारेण यतोहि यत्र अर्थं तदधिकं वा विकृतं भवति तत्र एकदेशन्यायेन कर्तुं न शक्यते। शेखरे परिभाषन्तु शेखरेपि इयं चर्चा तत्र एकदेशविकृतम् अनन्यवत् इति परिभाषायां विद्यते। तस्मात् अत्र स्थानिवत् सूत्रेणैव निर्वाहः कर्तव्यः इति एतावता आगतम्। इदानीम् अग्रे किञ्चित् गच्छामः। मूलं कः पठति वा? अहं पठामि वा? पठन्तु। अग्रिमः क्रमः आसीत् लुप्यत इति। लुप्यत इति यद्यपीह लोपो व्योर्वदि इत्यतो लोप इत्यनुवर्तते तच्च तत्र भावसाधनं तथापीह कर्मसाधनं हलिति प्रथमान्तेन सामानाधिकरण्यादिति भावः। इदानीं लोपः इति पदम् अनुवर्तते। कस्मात् सूत्रात्? लोपो व्योर्वलि इति सूत्रात् लोपः इति पदम् अनुवर्तते अस्मिन् सूत्रे। इदानीं लोपः इति पदं कीदृशं पदं? भावघयन्तं पदं। लुपधातोः भावे घये कृते लोपः इति पदं जायते। इदानीं परन्तु अस्मिन् सूत्रे कथम् अर्थः उपन्यस्तः दीक्षितेन? हल् लुप्यते इति। हल् लुप्यते। तर्हि भावघयन्तस्य अनुवृत्तौ अत्र लुप्यते इति कथं प्रयोगः कृतः? कर्मघयन्तत्वेन प्रयोगः कर्मत्वेन प्रयोगः कृतः। किमर्थम् इति चेत् तत्र हल् यतोहि सूत्रे कथमस्ति? कस्य लोपः विधीयते? लोपरूपव्यापारस्य कर्म किमस्ति अत्र? हल्। तत् कीदृशं पदं? प्रथमान्तम् अस्ति। प्रथमान्तं लोपः कस्य भवति? हलः। एवञ्च हल् प्रथमान्तम् अस्ति इति कृत्वा लोपः किं स्यात्? प्रथमान्तम् अस्ति चेत् कर्मत्वेन तत् प्रत्ययेन कर्मणः उक्तत्वात् इदानीं हल् इति प्रथमान्तं वक्तुं शक्यते। अन्यथा यदि लोपः इति उच्यते तर्हि प्रत्ययद्वारा भावघयन्तप्रत्ययद्वारा किं जातं? कर्म नोक्तम्। यदि कर्म नोक्तं चेत् तर्हि कर्मत्वेन अभिहितं यत् पदं किं पदं? हल् इति पदं। तत्र द्वितीयापत्तिः स्यात्। परन्तु सूत्रे यतोहि हल् इति प्रथमान्तं पदं निर्दिष्टं तद् आधारीकृत्य अत्र लोपयति अथवा लोपो भवति इति वक्तुं न शक्यते इति कृत्वा अत्र लुप्यते इति उक्तं। किम् आधारीकृत्य? हल् इति प्रथमान्तं पदम् आधारीकृत्य। अत्र यद्यपि पूर्वसूत्रात् आगतं यत् पदं लोपः इति पदं भावघयन्तं तथापि अत्र कर्मघयन्तत्वेन परिवर्त्यते विपरिणम्यते इति उच्यते। लुप्यत इति यद्यपि यः लोपो व्योर्वलि इत्यतो लोप इत्यनुवर्तते तच्च तत्र भावसाधनं। कुत्र भावसाधनं? लोपो व्योर्वलि इत्यत्र लोपः इति पदं भावघयन्तं पदं भावसाधनं पदं। तथापि इह अस्मिन् सूत्रे हल्ङ्याभ्यदीर्घासुदिस्य पृक्तं हल् इति सूत्रे कर्मत्वेन विपदिश्यते। किमर्थं? नो चेत् हल् इत्यनेन सह सामान्याधिकरण्यं लोपः इति पदस्य न स्यात्। अतः कर्मत्वेन यदि अत्र कर्मणि घय अस्ति इति वदामश्चेत् तदानीं हल् इति प्रथमान्तेन सह तस्य समानाधिकरण्यं वक्तुं शक्यते। तस्मात् तथापि यः कर्मसाधनं हल् इति प्रथमान्तेन समानाधिकरण्यात् इति भावः। अग्रे शब्दरत्नं किञ्चित् पश्यामः। कोऽपि पठति वा? प्रथमान्तेनेति यद्यपि तस्मादित्युत्तरस्य इत्युक्तेः षष्ठ्यं तथापि संभवति तथापि बहुषु पदेषु विभक्ति परिणामकल्पनापेक्षया आगन्तुक लोपशब्दे एव अर्थान्तरकल्पनम् उचितमिति भावः।
इदानीम् अन्यः कश्चन उपायः अत्र प्रदर्श्यते। अत्र हल्ङ्याभ्यः इति पञ्चम्यन्तं निर्दिष्टमस्ति इति कृत्वा तस्मात् इत्युत्तरस्य इति परिभाषायाः उपस्थितिः भवति। इदानीं तेन तया परिभाषाया किम् उपस्थाप्यते? उत्तरस्य इति उपस्थाप्यते। एवं च उत्तरस्य उपस्थाप्यते चेत् उत्तरस्य हलः लोपो भवति इति वक्तुं शक्यते खलु। षष्ठ्यन्ततया हल् पदस्य इदानीं यतोहि एभ्यः परः कस्य लोपः भवति? हलः लोप। अतः उत्तरस्य इति पदेन समानाधिकरण्यं सम्पादयितुं हलः इति पदस्य यदि विपरिणामः क्रियते षष्ठ्यन्ततया उत्तरे विद्यमानः कः लुप्यते? हल् लुप्यते। एवं च उत्तरस्य इति पदेन समानाधिकरण्य स्थापनाय हलः इति यदि विपरिणामः क्रियते तदानीं भावभयन्तेनापि अर्थः सिद्ध्यति खलु। हलः लोपो भवति इति वक्तुं शक्यते, भावभयन्तत्वेनापि वक्तुं शक्यते। तथापि तथा करणे क्लेशः। किमर्थम् इत्युक्ते हल् इत्यनेन सम्बद्धानि पदानि बहूनि सन्ति। हल् कीदृशं स्यात्? अपृक्तं स्यात्। तच्च अपृक्तं कस्य भवति? सूति सि। एतानि सर्वाणि पदानि प्रथमान्ततया उपदिष्टानि सन्ति। इदानीं हलः इति यदि षष्ठ्यन्ततया तत्र विपरिणामः क्रियेत तदानीम् अत्रापि एतेषु पदेष्वपि विशेषणत्वेन उपदिष्टानां पदानामपि षष्ठ्यन्तत्वेन विपरिणामः कर्तव्यः। एवं च बहूनां पदानां विपरिणाम अपेक्षया आगन्तुकः यः लोपः इति शब्दः तस्य एकस्य शब्दस्य कर्मघयन्तत्वेन विपरिणामे न कश्चन क्लेशः। लाघवं च इति कृत्वा किमर्थं हलः इति कृत्वा पुनः त्रयाणामपि पदानां विपरिणामः? अस्तु, एकं यत् पदम् आगतं हल् इति पदं तस्यैव विपरिणामं कृत्वा वयम् अर्थं कल्पयामः। अतः षष्ठ्यन्तपक्षः तथा न समीचीनः इति शब्दरत्नकृताम् आशयः। प्रथमान्तेन इति हल् इति पदं यत् प्रथमान्तं तद् स्वीकृत्य वदति प्रथमान्तेन इति। यद्यपि तस्मात् इत्युत्तरस्य इत्युक्तेः षष्ठ्यन्ततापि सम्भवति तथापि बहुषु पदेषु विभक्तिविपरिणामकल्पन अपेक्षया लोपशब्दयः आगतः पूर्वसूत्रा लोपो वेर्वलिसूत्रा आगन्तुकलोपशब्दे एव अर्थान्तरकल्पनम् उचितम् इति भावः। तस्मात् अत्र यत् पदं लोपः इति पदम् आगतं तस्य कर्मघयन्तत्वेन विपरिणामः क्रियते। अयमेव सिद्धान्तः अत्र। अग्रे किमिति? हल्ङ्याभ्यः इति पञ्चम्यन्तं निर्दिष्टं खलु। पञ्चमी श्रुत्वा का परिभाषा उपदिष्टते? तस्मात् इति परिभाषा किं पदम् उपस्थापयति? उत्तरस्य किं? हल्। तस्य विशेषणं किमस्ति? अतः उत्तरस्य यदि षष्ठ्यन्तता यतोहि उपस्थाप्यते तेन सूत्रेण तर्हि तद्विशेषणत्वेन हल् इति तस्य विपरिणामः कर्तुं शक्यते खलु। एवं खलु। कर्मसाधन इदानीं सः नाङ्गीकरोति। भावसाधना एव भवतु, षष्ठ्यन्ततया विपरिणामः क्रियते चेत् भावसाधनं यत् पदम् आगतं तत् तथैव तिष्ठति, तत्र विपरिणामः मास्तु। विपरिणामः अत्र भवतु इति अस्य आशयः। मास्तु अस्य विपरिणामेन बहूनां पदानां विपरिणामः कर्तव्यः, अतः तद् मास्तु। एकस्यैव पदस्य लोपः इति पदस्य कर्मघयन्तत्वेन विपरिणामो भवतु इति। अवगतम्? अग्रे मूलं दीर्घग्रहणं किम्? अतिखट्वः निष्कौशाम्बिः। कुत्र अस्ति? तदग्रे किञ्चिदस्ति। ननु सूतिसि अस्य अग्रे अस्ति। दीर्घग्रहणं किम्? अतिखट्वः निष्कौशाम्बिः। ननु इह समस्तस्य ज्ञाबन्धत्वं नास्ति। अस्तु, इदानीं सूत्रे दीर्घग्रहणं किमर्थम् इति जिज्ञासा कृता। दीर्घात्
परः दीर्घादिति कस्य विशेषणं ज्ञापो भवितः एवं च दीर्घादिति पदं किमर्थम् इति जिज्ञासा तत्र कौमुद्यामेव कृता तत्र उदाहरणम् इदमेव अतिखट्वः निष्कौशाम्बि कौशाम्बि इति ङिमन्तं पदं खट्वा इति आवन्तं पदम् इदानीम् अनयोः यदा समासः क्रियते अतिखट्वा खट्वाम् अतिक्रान्तः कश्चित् अत्यादयः क्रान्त्याद्यर्थे द्वितीयया इत्यनेन यदा समासः क्रियते तर्हि अतिखट्वा इति जाते गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः भवति तदानीं किं पदं जायते अतिखट्व इति पदं जायते इदानीम् अतिखट्व इति पदं जाते इदानीं यदि दीर्घग्रहणं सूत्रे नास्ति तर्हि अतिखट्व इत्यत्र आवन्तत्वम् आसीत् इदानीम् उपसर्जन तस्य ह्रस्वः कृतः अतः ह्रस्व तस्य स्थानिवद्भावेन आवन्तत्वं प्रकल्प्य ततः परं सोः लोपः कल्पयितुं शक्यते खलु कर्तुं शक्यते खलु खट्वा इति पदम् आवन्तम् आसीत् उपसर्जन ह्रस्वः जातः इदानीम् आवन्तत्वं तु अस्ति एव परन्तु तस्य ह्रस्वः जातः अतः स्थानिवद्भावेन तस्य आवन्तत्वं प्रकल्प्य इदानीं सोर्लोपः कर्तुं शक्यते अतः दीर्घग्रहणं दीर्घे ग्रहणे कृते किं जायते दीर्घः यः आवन्तः इति अर्थः आयाति यद्यपि अयम् आवन्तः इदानीं परन्तु दीर्घत्वेन नास्ति इदानीं ह्रस्वः सञ्जातः अतः अस्य लोपो न भवति अतः दीर्घग्रहणस्य प्रयोजनम् अतिखट्वः इत्यत्र सुलोपः न स्यात् अन्यथा अत्रापि आवन्तत्वेन सुलोपापत्तिः तथैव निष्कौशाम्बि इत्यत्रापि कौशाम्बि इति ङिमन्तमिदं पदम् इदानीं तस्य यदा समासः तथैव अत्रापि ह्रस्वः गोस्त्रीरूपसर्जनस्य इति ह्रस्वः यदा ह्रस्वः इदानीं निष्कौशाम्बि इति ह्रस्वः जातः इदानीम् अत्रापि ङन्तत्वम् आरोप्य इदानीम् अत्रापि सुलोपापत्तिः दीर्घादिति उक्ते सति अत्र दीर्घत्वं नास्ति इति कृत्वा सुलोपः न भवति इति कौमुद्याम् अयं विषयः उपन्यस्तः तदेव मनोरमायामपि दीर्घग्रहणं किम् अतिखट्वः निष्कौशाम्बि अतः दीर्घग्रहणस्य प्रयोजनम् अत्र सुलोपो मा भूत् इत्येतदर्थम् ननु इह समस्तस्य ज्ञावन्तत्वं नास्ति अयं वदति अस्तु भो इदानीं यद्यपि खट्वा इत्यस्य आवन्तत्वं कौशाम्बि इत्यस्य ङन्तत्वम् अस्ति परन्तु समुदायः यत् पदं समुदायं यत् पदम् अस्ति अतिखट्वा तस्य तु ङन्तत्वं नास्ति केवलं तद् अन्तर्गतस्य खट्वा इति पदस्य आरोपयितुं शक्यते परन्तु समुदायस्य तु आवन्तत्वं प्रकल्पयितुं न शक्यते एवं च सुप्रत्ययः कस्मात् जातः समुदायात् जातः खलु तर्हि समुदायस्य ङन्तत्वं नास्ति आवन्तत्वं नास्ति इति कृत्वा सुलोपो न भवत्येव खलु यद्यपि अवयवीभूतस्य तस्य ङन्तत्वम् आवन्तत्वम् अस्ति परन्तु समासे जाते समुदायस्य ङन्तत्वम् आवन्तत्वं नास्ति सुप्रत्ययश्च कस्माद् विहितः समुदायात् विहितः इति कृत्वा एवमेव सुलोपो न भवति तदर्थं दीर्घग्रहणं किमर्थम् अतः दीर्घग्रहणस्य प्रयोजनं नास्ति दीर्घग्रहणस्य यत् प्रयोजनं भवद्भिः प्रदर्शितम् एवमेव सुलोपो न भवति तदर्थं दीर्घग्रहणं न कर्तव्यम् इति वदति दीर्घग्रहणं किम् अतिखट्वः निष्कौशाम्बिः ननु इह समस्तस्य ज्ञावन्तत्वं नास्ति न च स्त्रीप्रत्यये तदादिनियमो नास्ति इति वाच्यम् इदानीं तस्य समाधानं वक्तुं क्रमते न च स्त्रीप्रत्यये तदादिनियमो नास्ति प्रत्ययग्रहणे यस्माद् विहितः तदादि तदन्तस्य ग्रहणं भवति इदानीं ङन्त ङि आबिति प्रत्यय तदानीं तदादिनियमः आरोप्यते अतः यस्मात् ङि विहितः कस्माद् विहितः कौशाम्बि इति पदात् आप कुतः विहितः खट्वा एवं च तदादिनियमः सामान्यतया अस्ति परन्तु स्त्री प्रत्यय तदादिनियमः नास्ति खलु स्त्री प्रत्यय तदादिनियमः नास्ति खलु तदग्रे आगच्छति
अयम् अन्यथा इदानीं प्रतिपादयति न च इति कथनेन स्वारस्यं तत्र शास्त्रकारस्य नास्ति। एवं च स्त्रीप्रत्यये तदादिनियमः नास्ति इति कृत्वा भवतु नाम खट्व इति पदस्य आवन्तत्वं कौशाम्बी इति पदस्य ङिमन्तत्वं परन्तु समुदायस्य तु नास्ति खलु। तर्हि इदानीं स्त्रीप्रत्यये तदादिनियमः नास्ति इति कृत्वा समुदायस्यापि इदानीं ङिमन्तत्वं वक्तुं शक्यते, आवन्तत्वं वक्तुं शक्यते। अतः दीर्घग्रहणम् अपेक्षते, सुलोपापत्तिः भवति खलु, दीर्घग्रहणम् अपेक्षते खलु इति न वक्तव्यं, तथा न वक्तव्यं। किमर्थम् इत्युक्ते स्त्रीप्रत्यये तदादिनियमः नास्ति इति कुत्र? इदानीं वदतु, परिभाषां वदतु। स्त्रीप्रत्यय यत्र स्त्रीप्रत्ययः अनुपसर्जनः, अर्थात् अनुपसर्जन नास्ति। अत्र तु स्त्रीप्रत्ययः उपसर्जनीभूतः। निर्गत खट्वाम् अतिक्रान्तः कश्चित् इति कथनेन खट्वा इति यत् आवन्तं पदमस्ति तस्य प्राधान्यमस्ति वा? आवन्तस्य प्राधान्यमस्ति वा? खट्वाम् अतिक्रान्तः कश्चित् अन्यः। तर्हि समुदाय स्त्रीप्रत्ययस्य प्राधान्यमस्ति वा? उपसर्जनत्वम् अनुपसर्जनत्वमस्ति वा? नास्ति खलु। अतः तदादिनियमः नास्ति इति कुत्र? अनुपसर्जने। अत्र तु स्त्रीप्रत्ययस्य उपसर्जनत्वम् अस्ति, अतः अत्रापि तदादिनियमः अस्ति एव। तर्हि तदादिनियमः यदा भवति तर्हि ङन्तं किं पदं भवति? खट्वा इति पदं भवति, न तु समुदाय। अतः इदानीं दीर्घग्रहणं नापेक्षते, दीर्घग्रहणं नापेक्षते। न च स्त्रीप्रत्यये तदादिनियमो नास्ति इति वाच्यम्। अनुपसर्जने हि तथा। अनुपसर्जने यद्यपि तदादिनियमः नास्ति, परन्तु अत्र स्त्रीप्रत्ययः उपसर्जनीभूतः इति कृत्वा अत्र तदादिनियमः प्रवर्तते। समुदायादिदानीं समुदायस्य ङन्तत्वं वक्तुं न शक्यते इति कृत्वा सुलोपो न भवति, तदर्थं दीर्घग्रहणं मास्तु। अनुपसर्जने हि तथा। इह तु उपसर्जनत्वात् तदादिनियमो अस्ति एव, सत्यं। तदानीं दीक्षितवत् एवं स्त्रीप्रत्यये चानुपसर्जने, अनुपसर्जने एव तथा भवति, अत्र उपसर्जनीभूतः अस्ति इति कृत्वा तदादिनियमः अस्ति। तथापि सत्यम्, एवम् अङ्गीकृतं। तथापि उत्तरपदस्य ज्ञावन्तत्वेन सोः ततः परत्व अनपायात्। यद्यपि समुदायस्य ङत्वं नास्ति, परन्तु उत्तरपदस्य समष्टिभूतस्य उत्तरपदस्य समष्टिभूतं पदं खट्वा इति, तस्य आवन्तत्वं तु अस्ति एव खलु। समष्टिभूतं पदं कौशाम्बी इति, तस्य ङन्तत्वं तु अस्ति एव खलु। एवं च उत्तरपदस्य ङन्तत्वम् आवन्तत्वम् अङ्गीकृत्य सुलोपस्तु प्राप्नोति, तन्माभूत् इत्येतदर्थं दीर्घग्रहणमत्र कृतं। दीर्घग्रहणस्य प्रयोजनं वदति, दीर्घग्रहणस्य प्रयोजनं भवति। यदि अत्र दीर्घग्रहणं न स्यात् तर्हि उत्तरपदस्य ङन्तत्वम् आवन्तत्वम् अङ्गीकृत्य सुलोपापत्तिः तन्माभूत् इत्येतदर्थं दीर्घग्रहणम् अपेक्षते। अवगतम् आचार्यः? तदेव अग्रे आगच्छति तत् विहितविशेषणत्वं नास्ति अत्र। पूर्वम् उक्तम् अस्माभिः, ङन्तात् विहितस्य सुलोपः इति नास्ति, तस्मात् परः भवति चेत् तावता अलम्। एवं तत् उत्तरपदस्य ङन्तत्वम् अस्ति, तस्मात् परस्तु अस्ति एव, सुप्रत्ययः अस्ति खलु। विहितविशेषणं यदि स्यात् तदानीं ङन्तात् विहितस्य सुलोपः स्यात् इति वक्तुं शक्यते, परन्तु विहितविशेषणं नाङ्गीक्रियते अत्र। अतः उत्तरपदस्य ङन्तत्वम् आवन्तत्वं स्वीकृत्य अत्र सुलोपापत्तिः तन्माभूत् इत्येतदर्थम् अत्र दीर्घग्रहणं सूत्रे कृतम्। स्पष्टं? स्पष्टं? इह तु उपसर्जनत्वात् सत्यं, तथापि उत्तरपदस्य ङावन्तत्वेन सोस् ततः परत्व अनपायात्। इदमिदानीमेव न हि इदं विहितविशेषणम् इति अवोचाम। अत्र विहितविशेषणं नास्ति इति कृत्वा, यद्यपि तस्मात् विहितस्य सुलोपः इति अर्थः नास्ति, तस्मात् परः अस्ति चेत् तावता अलम्। एवं च उत्तरपदस्य ङन्तत्वम् आवन्तत्वम् अङ्गीकृत्य सुलोपापत्तिः अस्ति एव,
तन्मा भूत् इत्यर्थं दीर्घग्रहणम् अपेक्षते। न हि इदं विहितविशेषणमिति अवोचामः पूर्वम् अस्माभिः उक्तमेव। अवोचामः वचधातोः लुङि उत्तमपुरुष बहुवचने इदम् अवोचामः। अवोचम् अवोचाव अवोचाम वयम् अवोचाम। शास्त्रकाराणां शैलीं पश्यन्तु, तत् भवतां शैल्यामपि आगच्छतु लेखने क्रमशः, तदानीं शास्त्रस्य माहात्म्यं भवति। लेखनमपि काचित् कला विद्यते। ज्ञातस्य विषयस्य कथम् उपस्थापनं तदपि प्राधान्यं भजते। बहु किञ्चित् अस्माभिः ज्ञायते, परन्तु तस्य यदि उपस्थापनं न सम्यक् भवति चेत् तद् उच्यते कालिदासेन। मन्थनः वदति श्लिष्टा क्रिया कस्यचिदात्मसंस्था संक्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधुसशिक्षकाणां धूरि प्रतिष्ठापयितव्य एव इति कालिदासः मालविकाग्निमित्रे वदति। श्लिष्टा क्रिया कस्यचिदात्मसंस्था, बहु किञ्चित् तेन अधिगतं, श्लिष्टा क्रिया कृता बहु किञ्चित् तेन अधिगतं, परन्तु संक्रान्तिः सम्यक् नास्ति, सम्यक् उपस्थापनं तस्य नास्ति, तन्न कार्याय भवति। श्लिष्टा क्रिया कस्यचित् आत्मसंस्थमस्ति, आत्मनि अस्ति, परन्तु तस्य बहिरानयनं सम्यक् नास्ति चेत् तन्न कार्याय भवति। श्लिष्टा क्रिया कस्यचित् आत्मसंस्था संक्रान्तिरन्यस्य विशेषयुक्ता, अन्यः कश्चित् अल्पं जानाति परन्तु बहु सम्यक् उपस्थाप्य, तादृशाः बहवः भवन्ति। न्यूनं जानन्ति परन्तु उपस्थापनशैली बहु सम्यक् भवति, तदपि न सम्यक्, यतोहि ज्ञानमपि अपेक्षते। एवं च श्लिष्टा क्रिया ज्ञानं, श्लिष्टा ज्ञानम् अत्र ज्ञानम् इत्यर्थः, ज्ञानम् अपेक्षते, तेन सह संक्रान्तिः सम्यक् उपस्थापनमपि अपेक्षते। श्लिष्टा क्रिया कस्यचित् आत्मसंस्था संक्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधुसशिक्षकाणां, यस्य एतत् उभयं भवति, अर्थात् सम्यक् ज्ञानं सम्यक् उपस्थापनं। यस्योभयं साधुसशिक्षकाणां धूरि प्रतिष्ठापयि, तादृशः शिक्षकः समाजे प्रतिष्ठापयितव्यः इति कालिदासः निर्दिशति तदानीं। अतः शास्त्रकाराणाम् एतादृशीं शैलीं वयम् अनुसरामः, नूनम् अनुसरामः। न हि इदं विहितविशेषणम् इत्यवोचाम अत एव बहुश्रेयसी इत्यत्र सुलोपः। अत एव विहितविशेषणं नास्ति इति कृत्वा बहुश्रेयसी इत्यत्रापि सुलोपः भवति। कथं? यतोहि श्रेयसी इति पदं ज्ञन्तम् अस्ति, परन्तु बहुश्रेयसी इति पदं ज्ञन्तं नास्ति। यदा समासः क्रियते बह्व्यः श्रेयस्यः यस्य, यस्य सः बहुश्रेयसी, तन्मग्रे आगच्छति। दीर्घैकारान्त शब्द चर्चायां युस्त्राख्योनदि इत्यत्र इदं पदम् आगच्छति। श्रेयसी इति पदं यद्यपि ज्ञन्तमस्ति, परन्तु बह्व्यः श्रेयस्यः यस्य सः बहुश्रेयसी, इदानीम् ईकारान्तत्वम् अस्ति तस्य, कस्य अस्ति किमन्तत्वं? श्रेयसी इति पदस्य, परन्तु समुदायस्य तु नास्ति खलु। अतः यदि विहितविशेषणं स्यात् तर्हि सुप्रत्ययः कस्मात् विहितः? समुदायाद् विहितः, न तु श्रेयसी शब्दात्। तर्हि समुदायस्य ज्ञन्तत्वं नास्ति इति कृत्वा सुलोपः न स्यात्। परन्तु श्रेयसी इति पदस्य ज्ञन्तत्वम् आश्रित्य, यतोहि ज्ञन्ताद् विहितस्य सुलोपः इति अर्थः नास्ति, ज्ञन्तात् परः सुलोपो भवति, विहितविशेषणं नास्ति, तत्परं यदि सु अस्ति चेदपि तस्य लोपो भवति इति अर्थकल्पनेन बहुश्रेयसी इत्यत्र सुलोपो भवति। शङ्का अस्ति? न हि इदं विहितविशेषणम् इत्यवोचाम अत एव बहुश्रेयसी इत्यत्र सुलोपः। निष्कौशाम्बी इत्यत्र सुलोपो नास्ति। किमर्थं नास्ति? दीर्घग्रहणात्। अत्र तु दीर्घः अस्ति इति कृत्वा सुलोपो भवति। अग्रे शब्दरत्नम्। निष्कौशाम्बी इत्यत्र दीर्घः नास्ति खलु, अतिखट्वः इत्यत्र दीर्घः नास्ति खलु, अतः तत्र सुलोपो न भवति।
बहुश्रेयसी इत्यत्र दीर्घः अस्ति इति कृत्वा सुलोपो भवति खलु। अस्तु अग्रे शब्दरत्नं कः पठति? ननु सुतिसीति प्रत्यये यस्मात् स विहितः तदादेः इत्युपस्थित्या तस्य हल्ङ्याभ्यः इति विशेषणमिति हल्ङ्यावन्तात् अदादेः तदादे हल्ङ्यावन्तात् तदादेः परस्येत्यर्थेन प्रकृत्यापेक्षात् उपसर्जन स्त्री प्रत्यये तदादि नियमसत्वाच्च प्रकृतेर्यावन्तत्वात् तत्त्वाभावेन नात्र दोषः इत्यत आह। अतएव अस्तु ननु सूतिसि प्रत्ययः इदानीं तमेव पक्षम् अङ्गीकृत्य शब्दरत्नकारः वदति सूतिसि इति प्रत्ययः तत्र अस्ति। सूतिसि इति प्रत्ययः अस्ति इति कृत्वा यस्मात् विहितस्तदादिति तदादि इत्यस्य उपस्थितिः भवति। सूतिसि इति लक्ष्यीकृत्य तदादेः उपस्थितिः भवति। तदादिः कः? न सूत्रे इदानीं सूत्रं विचारयामः। सूतिसि इति प्रत्ययं दृष्ट्वा तदादिः उपतिष्ठते खलु। इदानीं सूतिसि कस्मात् विधीयते? हल्ज्ञावन्तात् विधीयते। एवं च तर्हि तदादेः विशेषणं किं जातं? हल्ज्ञाभ्यः विशेषणं जातं। यदा विशेषणं जातं येन विधिस्तदन्तस्य विशेषणस्य तदन्तविधिः भवति। तदन्तविधिः भवति चेत् कथम् अर्थः स्यात्? हलन्त अत्र उच्यते हल्ज्ञावन्तात् तदादेः हल्ज्ञावन्तात् तदादेः हलन्त तदादेः ज्ञावन्त तदादेः एवम् अर्थः सम्पद्यते। कथम् अर्थः जातः? इदानीं सूतिसि इति प्रत्ययं दृष्ट्वा तदादि उपतिष्ठते। तदादिपदेन कस्य ग्रहणं? हल्ङ्याव् इत्यादीनां ग्रहणं। विशेषणस्य तदन्तविधिः भवति येन विधिस्तदन्तस्य। तर्हि कथं स्यात्? हलन्त ज्ञावन्त तदादेः। अर्थः कथं स्यात्? हलन्त तदादेः ज्ञावन्त तदादेः खलु। एवम् अर्थः स्यात्। एवं च तदेव ननु सूतिसि प्रत्ययः यस्मात् स विहितः तदादे इति उपस्थित्या तस्य हल्ङ्याभ्यः इति विशेषणमिति हल्ङ्यावन्तात् तदादेः परस्य इति अर्थेन एवम् अर्थः सम्पद्यते। इदानीं हल्ङ्यावन्तात् तदादेः परस्य सूतिसि इत्या अपृक्तहलः लोपो भवति इति अर्थः सम्पद्यते। एवं च हलन्त तदादेः परस्य सोः लोपः ज्ञावन्त तदादेः परस्य सोर्लोपः भवति इति अर्थः जायते। एवं जाते हल्ज्ञावन्तात् तदादेः परस्य इत्यर्थेन प्रकृत्य आक्षेपात् प्रकृति आक्षिप्यते। प्रकृति का अत्र हलन्त तदादि ज्ञावन्त तदादि आक्षिप्यते। एवं च आक्षिप्यते उपसर्जन स्त्री प्रत्यय तदादि नियम सत्वा उपसर्जन स्त्री प्रत्यय तदादि नियम अस्ति। अनुपसर्जन नास्ति, उपसर्जन तो अस्ति। तर्हि अत्र निष्कौशाम्बी अतिखट्वा इत्यत्र स्त्री प्रत्ययः किं भूतः अस्ति? तर्हि तदादि नियमः अस्ति एव। तदादि नियमः अस्ति एव। एवं च तदादि नियमः यदा अस्ति तर्हि इदानीं यन्तत्वम् आवन्तत्वं कस्य अस्ति? समुदायस्य नास्ति। समुदायस्य नास्ति। समुदायस्य यन्तत्वम् आवन्तत्वं नास्ति। अवयवीभूतस्य खट्वा इति पदस्य कौशाम्बी इति पदस्य। इदानीं प्रकृतिः का जाता? प्रकृतिः हलन्त तदादि ज्ञावन्त तदादि इति प्रकृतिः संजाता। उपसर्जने भूतः यः स्त्री प्रत्ययः तत्र तदादि नियमः अस्ति। तदादि नियमः अस्ति। एवं च तदादि नियमः यदा अस्ति तर्हि ङी इत्यनेन ञन्त इति कथनेन कस्य ग्रहणमस्ति? कौशाम्बी। आवन्त इत्यनेन कस्य ग्रहणमस्ति? खट्वा। समुदायस्य तु ञन्तत्वम् आवन्तत्वं नास्ति खलु। एवं च तदेव हल्ङ्यावन्तात् तदादेः परस्य इत्यर्थेन प्रकृत्याक्षेपात् उपसर्जन स्त्री प्रत्यये तदादि नियमः सत्वात् च प्रकृते नाम निष्कौशाम्बी अतिखट्वा इत्यत्र ज्ञावन्तत्व अभावेन
समुदायस्य ज्ञावन्तत्व अभावो विद्यते खलु तदादिनियमः अस्ति खलु तदादिनियमः अस्ति चेत् तस् ञन्तस्य प्रकृतिः कः भवति इदानीं कौशाम्बी इति भवति न तु समुदायः आवन्तस्य प्रकृतिः का भवति खट्वा इति न तु समुदायः एवं च इदानीं प्रकृते ज्ञावन्तत्व अभावेन समुदायस्य ज्ञावन्तत्व अभावेन लोपो न प्राप्नोति तदर्थं दीर्घग्रहणं नापेक्षते दीर्घग्रहणस्य प्रयोजन साधयितुम् अयम् उपक्रमः इदानीं समुदायस्य अनेन क्रमेण शब्दरत्नकृता किम् उक्तम् इत्थं यदि व्याख्यानं क्रियते सूतिसि इति लक्ष्यीकृत्य तदादेः उपस्थितिः भवति तदादेः विशेषणं किम् अस्ति हल्ङ्याभ्यः इति विशेषणत्वात् तदन्तविधिः एवं च हलन्तात् ज्ञन्तात् आवन्तात् परस्य सूतिसि इत्यादिना अप्रत्यहलः लोपो भवति इति अर्थकल्पनेन स्त्रीप्रत्यये अत्र तदादिनियमः अस्ति इति कृत्वा ज्ञन्तत्वम् आवन्तत्वं कस्य अस्ति कौशाम्बी खट्वा इत्यस्य न तु समुदायस्य एवं च समुदायस्य ज्ञन्तत्वम् आवन्तत्वं नास्ति इति कृत्वा सुलोपो सुलोपो एवमेव न भवति एवं च सुलोप वारयितुं दीर्घग्रहणस्य अपेक्षा अवगतम् किञ्चित् शान्तमनसा चिन्तयन्ति चेत् इतोपि स्पष्टं भवति किम् अभिधानं भवतः किं नाम राघवेन्द्र राघव अवगतम् उपरि गच्छति वा किञ्चित् पठित्वा आगच्छन्तु श्वः यदि पुनः शङ्का मनसि भवति चेत् पुनः अपाकरिष्यामः किञ्चित् शान्तमनसा चिन्तयन्तु कथं शब्दरत्नकारेण कथं व्यवस्था अत्र कृता इति दीर्घग्रहणस्य प्रयोजनं साधयितुं दीर्घग्रहणं नापेक्षते इत्थमेव समुदायस्य ञन्तत्व आवन्तत्व अभावः अस्ति इति कृत्वा अत्र एवमेव सुलोपो न भवति अतः दीर्घग्रहणं मास्तु इति प्रतिपादयितुम् अयं कश्चन उपक्रमः शब्दरत्नकृता कृतः भवितुम् अर्हति दीर्घग्रहण कथं दोषः जायते ज्ञन्तत्वमस्ति खलु विहितविशेषणं नास्ति खलु तत्र विहितविशेषणं नास्ति परन्तु अस्ति खलु सु प्रत्ययः अस्ति खलु खलु किं कार्यं कुत्र बहुश्रेयसी इत्यत्र बहुश्रेयसी इत्यत्र किमर्थं लोपो न भवति श्रेयसी इति पदं निवन्तत्वं तु तस्य अस्ति एव विहितविशेषणं नाङ्गीकृतं तर्हि श्रेयसी इति पदात् परं सु अस्ति खलु सुलोपो भवति खलु किमर्थम् अतः दीर्घग्रहणं नापेक्षते इति दीर्घग्रहणस्य प्रयोजनम् अस्मिन् सूत्रे नास्ति इति एतावता प्रतिपाद्यते पुनः तस्य समर्थनमपि अग्रे अस्ति कुत्र अपेक्षते इति एतावता दीर्घग्रहणं नापेक्षते इति अयं न सिद्धान्तः पूर्वपक्षिणा तावत् एतावता यत् प्रत्युदाहरणं दीक्षितेन दत्तं किं प्रत्युदाहरणं निष्कौशाम्बी अतिखट्वा एतदर्थं दीर्घग्रहणम् अपेक्षते इति यदुक्तं तदर्थं तु दीर्घग्रहणं नापेक्षते तत्तु अन्यथा सिद्ध्यति अतः तदर्थं दीर्घग्रहणं नापेक्षते इति एतावता दीर्घग्रहणस्य प्रयोजनं नागतं दीर्घग्रहणस्य प्रयोजनं किं प्रदर्शितमासीत् निष्कौशाम्बी विहितविशेषणं नास्ति तदादिनियमेन कौशाम्बी इति ज्ञन्तमस्ति नास्ति अतः सुलोपो न भवति
हाँ बहुश्रेयसी इत्यत्र भवत्येव कथं जायते बहुशः दीर्घः नास्ति खलु अभिहित हाँ दीर्घग्रहणं नास्ति इति पक्षे निष्कोशाम्बि इत्यत्रापि न न न अस्ति हाँ एवं नास्ति यद्यपि समुदाय इति उच्यते एवं समुदायस्य नास्ति आगन्तव्यं एवं एवं चेदपि अत्र भवति खलु अतः तस्य अपेक्षा वर्तते कस्य दीर्घग्रहण तदेव किमुक्तं तदादिनियमसत्त्वाच्च प्रकृते ज्ञावन्तत्व अभावेन कस्य ज्ञावन्तत्वम् अभावः अस्ति समुदायस्य हा? नात्र दोषः सुलोपः भवति इति यः दोषः सुलोपो भवति अयं दोषः तदर्थं दीर्घग्रहणम् अपेक्षते वस्तुतः अत्र सुलोपापत्तिः नास्ति किमर्थं नास्ति समुदायस्य ञन्तत्व आवन्तत्व अभावात् समुदायस्य नास्ति ञन्तत्वम् आवन्तत्वम् अतः सुलोपापत्तिः नास्ति यदि सुलोपापत्तिः नास्ति चेत् सुलोपापत्तिं वारयितुं यः प्रयत्नः भवद्भिः क्रियते कः प्रयत्नः दीर्घग्रहणं नापेक्षते न कथं न भवति हाँ हाँ तत्रापि सुलोपः न स्यात् परन्तु अयं न सिद्धान्तः एतावता दीर्घग्रहणस्य यत् प्रयोजनं तेन प्रदर्शितं तत् प्रयोजनम् उद्दिश्य अत्र वदति अन्यत्र तस्य व्यभिचारो भवति इति सविषयः भिन्नः परन्तु यत् प्रयोजनम् अत्र प्रदर्शितं दीर्घग्रहणस्य प्रयोजनं किं सुलोपापत्तिः वारयितुं दीर्घग्रहणम् अपेक्षते इति तदिदानीं किमिति पङ्क्त्यर्थं पुनः वदामि ननु सूतिसि इति प्रत्यये यस्मात् स विहितः तदादि इत्युपस्थित्य सूतिसि इति प्रत्ययः एते प्रत्ययाः तद प्रत्ययग्रहणेन किं भवति तदादेः उपस्थितिः भवति यस्मात् प्रत्ययविधिः तदादि प्रत्ययः एवं च प्रत्यय तदादेः उपस्थितिः भवति चेत् तदादेः विशेषणानि कानि भवन्ति हल् ङि आ एवं च विशेषणं यदा भवति तदानीं विशेषणस्य तदन्तविधिः येन विधिस्तदन्तस्य तेन कथम् अर्थः सम्पद्यते हलन्तात् ञन्तात् आवन्तात् विहितः नास्ति परः यः सुप्रत्ययः तस्य लोपो भवति इति अर्थः जायते ननु सूतीसि इति प्रत्यये यस्मात् स विहितः तदादि इत्युपस्थित्य तस्य हल्ङ्याभ्य इति विशेषणमिति हल्ङ्यावन्तात् तदादेः परस्य इत्यर्थेन इत्थमर्थः सम्पादितः इत्यर्थेन प्रकृत्या आक्षेपात् प्रकृति आक्षिप्यते तदा सूतिसि इत्यनेन प्रकृति कीदृशी सा प्रकृति हलन्त प्रकृति ञन्त प्रकृति आवन्त प्रकृति आक्षेपात् उपसर्जन स्त्री प्रत्यय तदादि नियमः सत्वात् उपसर्जनीभूता यः स्त्री प्रत्ययः तत्र तदादि नियमः अस्ति चेत् इदानीं ञन्तत्वं कस्य अस्ति समुदायस्य नास्ति तदादि उपस्थाप्यते कः उपस्थाप्यते कौशाम्बी इत्येव उपस्थाप्यते तदा कस्मात् किं विहितः तर्हि तस्य आदिः कः भवति समुदायः न भवति खलु तदादि इति किम् उपस्थापयति कौशाम्बी इत्येव उपस्थापयति ञन्तत्वेन किम् उपस्थापयति कौशाम्बी इति पदमेव उपस्थापयति आवन्तत्वेन खट्वा इति पदमेव उपस्थापयति वदतु हाँ बह्व्यः श्रेयस्यः यस्य अन्य पदार्थस्य प्राधान्यम् अन्य पदार्थस्य प्राधान्यम् किमिति
यस्मात् समीतः तदादेः हाँ। इत्यस्य उपस्थापनं भवति। एवं सूतिसीति कस्मात् विहितः ज्ञन्ताद् आवन्तात् खलु सूतिसीति प्रत्ययत्वेन तदादि नियमः भवति सूतिसीति यस्मात् विहितः कस्मात् विहितः ङि एवं हाँ सूतिसिति यस्मात् विहितः प्रकृतेः विहितः। हाँ। सः प्रकृतिः हलन्तः स्यात्, यन्तस्य अथवा आवन्तः स्यात्। एवं तस्मात् परस्य सूतिसिति लोगो हाँ ईदृशः एव अर्थः लभ्यते हलन्ताद् वा ण्यन्ताद् वा आवन्ताद् वा विहितः यः इत्येव अर्थः लभ्यते। विहितविशेषणम् इति वा विहितविशेषणं नास्ति विहितविशेषणं तस्मात् इत्युत्तरस्य इति परिभाषायाः उपस्थितत्वात् तत्र विहितविशेषणं नास्ति इति पूर्वम् उक्तं खलु न अर्थः तथा भाति चेदपि विहितविशेषणं तु अत्र नास्ति विहितविशेषणं नास्ति तस्मात् परः तावता तत्र शाम्यते उपशाम्यते समुदाय ज्ञान्तं नास्ति एवं मनोरमा कृतादौ तथैव उक्तं खलु यद्यपि समुदायात् नास्ति चेदपि अवयवीभूतस्य ज्ञान्तत्वम् अस्ति इति कृत्वा तावता सुलोपः भवति तद् वारयितुं दीर्घग्रहणम् अपेक्षते इति मनोरमा कृतादौ तथैव उक्तम् अत्र किञ्चित् भिन्नतया एभिः प्रकाश्यते मनोरमा कृतादौ तथैव उपस्थापितम् अवगतं वा न वा एवं एवं यस्मात् वेद तदादि कथं प्रत्ययग्रहणे यस्मात् विहितः कस्मात् विहितः अहल् ज्ञानं एवं एवं एतेषाम् आशयस्तु विहितविशेषणम् इति शब्दरत्नकृतां तु विहितविशेषणं नास्ति इति केन उक्तं दीक्षे मनोरमाकारेण उक्तम् अत्र एतेषाम् उपस्थापनेन ज्ञायते अत्र विहितविशेषणम् अङ्गीकृत्य एव इत्थं वदन्ति एवं एवं जातं तथा अर्थकल्पने विहितविशेषणं साक्षात् कण्ठरवेण न वदन्ति चेदपि इत्थम् अर्थस्वीकारे तु विहितविशेषणम् अङ्गीकृतम् इति भाति साक्षात् कण्ठरवेण अत्र ग्रन्थकारेण नोक्तं विहितविशेषणं तथापि इत्थम् अर्थकल्पनेन तु भाति यद् विहितविशेषणम् अङ्गीकृत्य एव उक्तम् न प्रकृते ज्ञावन्तत्व अभावेन समुदायस्य ज्ञावन्तत्वं नास्ति अतः तदर्थं सुलोपो न भवति अतः दीर्घग्रहणं मास्तु नात्र दोषः इत्यतः अत्र दोषो नास्ति अतः दीर्घग्रहणं मास्तु इति आह अग्रे अग्रे एवं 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 सिद्ध निष्कर्षतः तथैव अर्थः वर्तते एव दोषः यत्र उत्थापितः तन् लक्ष्यीकृत्य इदानीं प्रतिपादनं भवति दोषः कुत्र उत्थापितः निष्कौशाम्ये अर्थकट्वा इत्यत्र एवं स्वीकार्य तत्र दोषः अस्ति तु सपक्षः भिन्नः परन्तु अत्र तु दोषः नास्ति खलु एवं अग्रे एतत् सिद्ध्यर्थं येन विधिः इति परिभाषया शब्दरूपं विशेष्यमादाय तदन्तविधौ ततः प्रत्यग्रहणपरिभाषयोक्तं विशेष्यमादाय पुनस्तदन्तविधौ तिष्ठाण इति सूत्रेणन्ताद् अन्तादितिवत् ज्ञाबन्तान्तादित्यर्थस्य आवश्यकत्वेन दोषः अत एव इति कुत्र अस्ति तत्र मनो बहुश्रेयः विहितविशेषणं नास्ति इति कृत्वा
बहुश्रेयसी इत्यत्र सुलोपो भवति इति मनोरमाकारेण उक्तं। तमेव लिङ्गं तमेव अंशं स्वीकृत्य अत एव इति एतत् सिद्ध्यर्थं येन विधि इति परिभाषया शब्दरूपं विशेष्यमादाय टिट्ठाणे द्वेषजित्यत्र इति सूत्रे अण् इति कथनेन तत्र अण् इति अणित्यस्य शब्दस्वरूपम् आदाय तत्र तदादिनियमः आदौ उपस्थाप्यते। एवं च तदादिनियमः यदा तदादिनियमः उपस्थाप्यते। एवं च शब्दस्वरूपस्य तदादित्वं तस्मात् परः अण् इति। एवं च अनेन किं जातम् अण्णन्तं यत् शब्दस्वरूपम् अण्णन्तं यत् शब्दस्वरूपम् इति आगतम्। इति अण्णन्तम् इति शब्दस्वरूपम् आदाय अण्णन्तम् इति अर्थः कल्पितः। ततः पुनः प्रत्ययग्रहणे यस्माद् विहितः तदादि तदन्तस्य ग्रहणम् इति परिभाषया पुनः तदन्तग्रहणम्। एवं च कथम् अर्थः कल्प्यते तत्र अण्णन्तान्तात् अण्णन्तान्तात् अण्णन्तं तदन्तं यत् प्रातिपदिकं तस्मात् किं भवति खलु। एवम् अर्थः यथा तत्र कल्पितः अत्रापि प्रकृते ज्ञावन्तान्तात् तदादेः कथम् अर्थः भवति इति चेत् तदेव उच्यते एतत् सिद्ध्यर्थं येन विधि इति परिभाषया शब्दस्वरूपं विशेष्यमादाय पङ्क्तिं पश्यन्तु। एतत् सिद्ध्यर्थं येन विधि इति परिभाषया शब्दस्वरूपं विशेष्यमादाय तदन्तविधौ ततः प्रत्ययग्रहण परिभाषया उक्तं विशेष्यमादाय पुनस्तदन्तविधौ टिड्ढाणे इति सूत्रे अण्णन्तान्तादिवत् इतिवत् ज्ञावन्तान्तात् इत्यर्थस्य आवश्यकत्वात् आवश्यकत्वेन अत्र दोषः। कथम् इदानीं सूतिसि यथा अण्णन्तान्त इति अर्थः तत्र टिड्ढाणे इति सूत्रे कल्पितः अत्रापि सूति ज्ञाप् इति प्रत्ययम् आश्रित्य आदौ तदन्तविधि तदादेः उपस्थितिः भवति। एवं च तदन्तविधिः भवति। एवं च ज्ञन्तात् आवन्तात् इति अर्थः आगच्छति। पुनः सूतिसि इत्यनेन पुनः तदादि उपस्थाप्यते। तदादिः कः अस्ति इदानीं विशेषणत्वं ज्ञन्त आवन्त तस्य पुनः विशेषणत्वेन उक्तत्वात् पुनः तस्य तदन्तविधिः भवति। तेन कथम् अर्थः जायते ज्ञन्तान्तात् आवन्तान्तात् तदन्तग्रहणं द्विधा जातं। तदन्तग्रहणं द्विवारं जातं। ज्ञन्तान्तात् आवन्तान्तात् परः यः सु तस्य लोपो भवति इति अर्थः। टिड्ढाणे इति सूत्रे अण्णन्तादिवत् ज्ञावन्तान्तात् इत्यर्थस्य आवश्यकत्वेन अत्र दोषः। एवं च इदानीं ज्ञन्तान्तं यत् निष्कौशाम्बि इति पदं ज्ञन्तान्तं भवति। ज्ञन्तं किं पदं कौशाम्बि इति ज्ञन्तान्तं पदं किं भवति इदानीं दोषः आगच्छति। पश्यतु दोषः भवति। एवं च ज्ञन्तान्त इति एवं तदन्त विधिना यदा अर्थः कल्प्यते ज्ञन्तान्तात् परः सुलोपो भवति इति कथनेन इदानीं निष्कौशाम्बि इत्यत्र लोपः प्राप्नोति। ज्ञन्तान्त बहुशे निष्कौशाम्बि ज्ञन्तान्तं जातं खलु। ज्ञन्तं किं कौशाम्बि निष्कौशाम्बि ज्ञन्तान्तं ज्ञन्त तदन्तम्। एवं च इदानीम् अत्र सुलोपः प्राप्तः। सुलोपः प्राप्तः इति कृत्वा दीर्घग्रहणम् अपेक्षते। इदानीं दीर्घग्रहणस्य प्रयोजनं वदतु। अत्र सुलोपः प्राप्नोति खलु। एवं च ज्ञावन्तान्तादित्यर्थस्य आवश्यकत्वेन अत्र दोषः। सुलोपः प्राप्तः सुलोपो मा भूत् इत्येतदर्थं दीर्घग्रहणम् अपेक्षते। दीर्घग्रहणस्य प्रयोजनं साधयितुम् अयं कश्चन पुनः प्रयासः। ज्ञावन्तान्तात् इत्यर्थस्य आवश्यकत्वेन अत्र दोषः। तर्हि माला इति ज्ञन्तान्तं कथं भवति व्यपदेशिवत् भावेन अस्माकं अस्त्रमस्ति। यदि
बहुश्रेयसी इति ञन्तान्तं भवति। निष्कौशाम्बी इति ञन्तान्तं भवति। तर्हि माला इत्यादिषु कथं ञन्तान्तम् उपपादयितुं शक्यते, आवन्तान्तम् उपपादयितुं शक्यते इति चेत् तत्र व्यपदेशिवद्भावेन, व्यपदेशिवद्भावः जानन्ति एव भवन्तः। व्यपदेशिवद्भावः नाम एकस्मिन्नपि यथा तत्र सम्यक् लौकिकम् उदाहरणं प्रदर्शितं। देवदत्तस्य एक एव पुत्रः, स एव ज्येष्ठः स एव कनिष्ठः, स एव ज्येष्ठः स एव कनिष्ठः। अतः मुख्य व्यवहारः भवति, शास्त्र मुख्य व्यवहारः भवति। एवं च ञन्तस्यापि आवन्तस्यापि आवन्तान्तत्वेन व्यवहारो भवति। माला इत्यादौ तु व्यपदेशिवद्भावेन सिद्धिः इति भावः। दीर्घग्रहणस्य अन्यदपि प्रयोजनम् अत्र शब्दरत्नकारेण उच्यते। श्रविष्ठासु जातः अन्यत् प्रयोजनं, दीर्घग्रहणस्य भिन्नम् एतत् प्रयोजनम्। इदानीं सपक्षः गतः निष्कौशाम्बे, अतः दीर्घग्रहणम् अपेक्षते इति एतावता आगतम्। दीर्घग्रहणम् अपेक्षते। श्रविष्ठासु जातः श्रविष्टः इत्यादौ तद्धितलुकि स्त्रीप्रत्ययलुकि च श्रविष्टा इति पदा इति तत्र जातः इत्यनेन अण् प्रत्यये कृते इदानीम् अण् इत्यस्य लुक् भवति। अण् इत्यस्य लुक् भवति। तत्र सूत्रं बहु दीर्घं सूत्रमस्ति। श्रविष्टा फल्गुनी अनुराधा एतेषां परः अणः लुक् भवति, लुक् भवति। किन्तु श्रविष्टा शब्दात् तत्र जातः इत्यर्थे अण् प्रत्यये तस्य लुक् भवति, अणः लुक् भवति। लुकि कृते लुक्तद्धितलुकि इत्यनेन स्त्रीप्रत्ययस्यापि लोपः खलु। एवं च श्रविष्ट इति जातम्। इदानीं श्रविष्ठा इत्यत्र अणः लोपः, ततः स्त्रीप्रत्ययस्यापि टाप् इत्यस्यापि लोपो भवति। तदानीम् इदानीं श्रविष्ट इति जातम्। इदानीं तस्मात् यदा सु विधीयते, इदानीं श्रविष्ट इत्यत्र प्रत्ययलक्षणेन आवन्तत्वम् आनेतुं शक्यते वा न वा? एवं च आवन्तत्वम् आनीय अत्र आवन्तात् परः सु अस्ति इति कृत्वा अत्र सुलोपापत्तिः, अत्र सुलोपापत्तिः। अतः दीर्घग्रहणं क्रियते चेत् श्रविष्ट प्रत्ययलक्षणेन यद्यपि आवन्तत्वम् आगच्छति तथापि श्रविष्ट इत्यत्र तु दीर्घः नास्ति इति कृत्वा सुलोपो न भवति। अतः दीर्घग्रहणम् अपेक्षितः। श्रविष्टः इत्यत्र सुलोपो मा भूत् इत्येतदर्थमपि दीर्घग्रहणम् अपेक्षते इति अपरं प्रयोजनं शब्दरत्नकृता प्रदर्शितम्। यतोहि अत्र आप् इत्यस्य लोपे जातेपि प्रत्ययलोपे प्रत्ययलक्षणेन तावत् तस्य आनयन संभवात् अत्र सुलोपः प्राप्तः, तन्मा भूत् इत्येतदर्थं दीर्घग्रहणम् अपेक्षते इति अपरं प्रयोजनं शब्दरत्नकारेण। किमिति न सुलोपः माला इत्यत्र कथम् इति उक्ते व्यपदेशात् आवन्तान्तत्वं प्रकल्प्यते। इदानीं तत्तु अस्ति एव। अस्तु, परन्तु इदानीं तत्तु नापेक्षते। असहाय एव व्यपदेशिवद्भावः, ससहाय व्यपदेश सहाय अस्तु अस्ति एव खलु, असहाय व्यपदेशिवद्भावः नास्ति। तत्र ञन्तान्तत्वम् अस्ति एव, तत्र स्वतः एव अस्ति। अतः एकादेश अङ्गीकृत्य पुनः तस्य व्यपदेशिवद्भावेन कल्पनं नोचितम्। असहाय न उच्यते, ससहाय न उच्यते, असहाय उच्यते। एतावता तर्हि दीर्घग्रहणस्य प्रयोजनम् आगतं, यत् दीर्घग्रहणम् अपेक्षते, उभयत्रापि अपेक्षते। तदर्थमपि भिन्नमपि प्रयोजनं श्रविष्ठा इति प्रयोजनं मनोरमा कृता यत् न उक्तं तदपि प्रयोजनं शब्दरत्नकृता अत्र प्रदर्श्यते।
दीर्घग्रहणम् इत्यपि बोध्यम् स्यादेतत् गङ्गीयतेः क्विप् किञ्चित् इतोपि पठामः इदानीं दीर्घग्रहणस्य प्रयोजनं नास्ति इति प्रकल्प्यते यत् किञ्चित् उक्त्वा विरमामः स्यादेतत् इदानीं दीर्घग्रहणम् अपेक्षते इति एतावता आगतम् दीर्घग्रहणे कृतेपि दोषो जायते इति इदानीं प्रतिपादयति दीर्घग्रहणे कृतेपि इदानीं दोषो जायते कथम् इति चेत् गङ्गीयतेः क्विप् गंगा इति शब्दात् गंगाम् इच्छति इत्यर्थे क्यच् प्रत्यये कृते क्यच् प्रत्यय गंगाम् इच्छति इत्यर्थे क्यच् कृते सुपहात्मक क्यच् इति क्यच् प्रत्यये कृते क्यचिच इति दीर्घे आकारस्य ईकारे गंगी इति पदं जायते खलु गंगी इति पदम् आकारस्य स्थाने क्यचिच इत्यनेन आकारस्य स्थाने ईकारः विधीयते एवं च गंगी इति पदं जायते गंगी इति पदं यदा जायते तस्मात् परः क्विप् विधीयते तस्मात् परः क्विप् विधीयते क्विप् सर्वापहारी किमपि नावशिष्यते गंगी इति पदं जातम् इदानीं गंगी इति पदे जाते तस्मात् परः सु आगच्छति तस्मात् परः सु क्विप् कृते इदानीं कृदन्तत्वं प्रातिपदिकत्वम् आगतं चेत् सुप्रत्ययः विधीयते इदानीं गंगी इति शब्दात् सुप्रत्यये कृते इदानीं स्थानिवद्भावेन तत्र आवन्तत्वम् अस्ति ईकारः कस्य स्थाने जातम् आकारस्य स्थाने ईकारः विहितः एवं च स्थानिवद्भावेन आवन्तत्वं तत्र अस्ति एव गंगी इत्यत्र दीर्घत्वं सुतः एव अस्ति एवं च इदानीं सुलोपः दीर्घे ग्रहणे कृतेपि अत्र सुलोपः परन्तु सुलोपः तत्र नेष्यते गंगीः इत्यत्र सुलोपो नेष्यते दीर्घग्रहणस्य प्रयोजनम् अस्ति निष्कौशाम्बि इत्यादिषु प्रदर्शितम् इदानीं दीर्घे ग्रहणे कृतेपि गंगी इत्यत्र सुलोपः प्राप्तः तन्निवारयितुं भिन्नः कश्चन प्रयासः अत्र विधीयते स्यादेतत् गंगीयतेः क्विप् नाम आदौ क्यच् कृत्वा ततः परं क्विप् एवं च गंगी इति जाते तस्मात् सुविहितः इदानीं स्थानिवद्भावेन आवन्तत्वं दीर्घत्वं स्वतः अस्ति एव इति कृत्वा इदानीं सुलोपः प्राप्तः दीर्घग्रहणसत्त्वादपि अत्र सुलोपः इह इकारस्य स्थानिवद्भावेन आप्त्वात् दीर्घत्वाच्च अतिव्याप्तिः अत्र सुलोपः प्राप्तः न नेष्यते सत्यं नी ई आ इति प्रश्लिष्य दीर्घग्रहणस्य प्रत्याख्यानात् न कश्चित् दोषः इदानीं सुलोपः तत्र प्राप्तः अतः सुलोप निवारयितुं कश्चन प्रयासः विधेयः तत्र शब्दरत्नकारेण अपरमपि उदाहरणं प्रदर्श्यते किमिति अस्य स्त्री इत्यर्थे अकारात् परं स्त्रीत्वविवक्षायां ङीं विधीयते ई आगच्छति ई परं यस्य इति चेति अकारस्य लोपः ई मात्रं तिष्ठति अस्य स्त्री इत्यर्थे ई इति तिष्ठति इदानीं देवदत्तस्य ई देवदत्ते इति जायते देवदत्तस्य ई देवदत्ते इति जायते इदानीं देवदत्ते जाते अत्रापि किम् अस्ति एकारे स्थानिवद्भावेन ञन्तत्वम् आरोप्यते चेत् इतः परं सुलोपः अत्रापि भवति वस्तुतः देवदत्तेः इति पदं स्यात् किं स्यात् सुलोपः नेष्यते तत्र परन्तु इदानीं दीर्घे ग्रहणे कृते अत्र दोषः कुत्र गंगीः इत्यत्रापि सुलोपः प्राप्तः देवदत्तेः इत्यत्रापि सुलोपः प्राप्तः अस्य अपत्यं न अस्य स्त्री
स्त्रीत्व विवक्षायाम् अकारस्य स्त्रीत्व विवक्षायाम् अ इति यदि शब्दः अङ्गीक्रियते तस्मात् स्त्रीत्व विवक्षायाम् ङि प्रत्ययः ङि प्रत्यये कृते यस्य इति चैतन्येन अ इत्यस्य लोपः किम् अवशिष्यते इ मात्रम् अवशिष्यते इदानीं देवदत्तस्य इ इति समासः देवदत्तस्य इ किं जायते देवदत्ते देवदत्ते इति पदं जायते तस्मात् परः सु विधीयते इदानीं सु कृते एकारे तत्र गुणे कृते यः एकारः सम्पादितः तस्मिन् एकारे स्थानिवद्भावेन ङिवन्तत्वम् आरोप्यते यदा ङिवन्तत्वम् आरोप्यते ततः परस्य सुलोपो भवति सुलोपः प्राप्तः एवं च ग्रहेणापि एषु स्थलेषु गङ्गीः इत्यत्र सुलोपापत्तिः देवदत्तेः इत्यत्रापि सुलोपापत्तिः एकादेश प्रत्यक्षप्रवर्तते स्थानिवद्भावः हाँ एकादेश हाँ एकादेशं परादिवद्भावः भवति यथा पूर्वान्ते हाँ किमिति हाँ एकारे हाँ कथम् आगतं वदतु भवती एवम् एवं च एषु स्थलेषु अनयोः इत्युक्ते गङ्गीः देवदत्तेः इत्यत्र सुलोपः प्राप्तः ङि इ आप् इति प्रश्लिष्य दीर्घग्रहणस्य प्रत्याख्यानात् न कश्चित् दोषः एवं दीर्घग्रहणेऽपि दोषः तु तदवस्था एव इति कृत्वा तर्हि दीर्घग्रहणस्य किं प्रयोजनं किमपि नास्ति दोषस्तु अस्ति एव इति कृत्वा तर्हि दीर्घग्रहणं मास्तु तर्हि कथं व्यवस्था स्यात् इति चेत् ङि इ अर्थात् ईरूपः यः ङि दीर्घग्रहणं नास्ति निष्कोषाम् इत्यादिषु अव्यवस्था स्यात् खलु तत्र सुलोपो मा भूत् इत्येतदर्थं दीर्घग्रहणं कृतम् इदानीं दीर्घग्रहणं नास्ति तत्र सुलोपः प्राप्यते अतः तर्हि तत्र कथं व्यवस्था इति चेत् ङि इत्यत्र ईकारः प्रश्लिष्यते आप् इत्यत्र आकारः प्रश्लिष्यते स्थानिवद्वान् प्रश्लेषः क्रियते ङि इ आप् इति सवर्णदीर्घे सति ङि इत्येव अवशिष्यते आ इत्येव अवशिष्यते प्रश्लेषः अस्ति तस्य कथम् अर्थः इति चेत् ईरूपः यः ङन्तम् ईरूपं यद् ङन्तम् आरूपं यद् ङन्तम् आरूपं यद् आरूपं यद् आवन्तं तस्मात् परः सुलोपो भवति इदानीं निष्कौशाम्बी अतिखट्व इत्यादिषु ङीरूपं यद्यपि ङिवन्तत्वम् आरोप्यते तथापि ङीरूपत्वं दीर्घ इकारत्वं नास्ति दीर्घग्रहणेन खलु वारितः परन्तु दीर्घग्रहणेनापि दोषस्तु तदवस्थैव गङ्गीः देवतः इत्यादि दोषः तदवस्थैव अस्ति तस्मात् दीर्घग्रहणं मास्तु यदि दीर्घग्रहणं मास्तु तर्हि निष्कौशाम्बी अतिखट्व इत्यादिषु सुलोपः कथं वार्यते इति चेत् ईकारः आकार प्रश्लेषं कृत्वा ईरूपः यः यत् ङन्तम् आरूपं यत् आवन्तं तस्मात् परः सुलोपो भवति इति कथनेन निष्कौशाम्बी इत्यत्र ईरूपं ङन्तं नास्ति अतिखट्वः इत्यत्र आरूपम् आवन्तत्वं नास्ति इति कृत्वा सुलोपः निवार्यते यदर्थं दीर्घग्रहणं भवद्भिः क्रियते किमर्थं निष्कौशाम्बी अतिखट्व इत्यादिषु सुलोपो मा भूत् इत्येतदर्थं खलु तत्तु अनेन प्रश्लेषेणापि सिद्ध्यति अतः एवं प्रश्लेषं कृत्वा दीर्घग्रहणस्य प्रत्याख्यानात् न कश्चन दोषः इति वदति एवं प्रश्लेषं कृत्वा दीर्घग्रहणं नापेक्षते इति मनोरमा कृता दीर्घग्रहणस्य प्रयोजनं तेन स दोषस्तु तदवस्थेव तिष्ठत्येव स दोषस्तु दीर्घग्रहणेनापि स दोषः तिष्ठति अतः दीर्घग्रहणं मास्तु तत्र ङीरूपत्वं नास्ति सत्यं ङीरूपत्वं नास्ति तत्र गङ्गी इत्यत्र आवन्तत्वं नास्ति आरूपत्वं नास्ति गङ्गी इत्यत्र ईकारत्वं तु अस्ति एव परन्तु ई तु ङन्तनिष्ठं नास्ति खलु तत्र स्थानिवद्भावेन आवन्तत्वम् आनीयते दीर्घत्वम् ईकारस्य अस्ति
एवम् अतः अत्रापि सुलोपो न भवति। एवं च ईकारम् आकारं प्रश्लिष्य दीर्घग्रहणं प्रत्याख्यातं मनोरमाकारेण मास्तु, दीर्घग्रहणं मास्तु। यत् प्रयोजनं दीर्घग्रहणेन साध्यते तत् प्रश्लेषेणापि साधयितुं शक्यते। प्रश्लेषेण न कश्चन गौरवमपि नास्ति, गौरवमपि नास्ति। गौरवं भवति चेत् किमपि कथयितुं शक्यते, गौरवमपि नास्ति इति कृत्वा एवं प्रश्लिष्य दीर्घग्रहणं प्रत्याख्यातं मनोरमाकारेण। अग्रे शब्दरत्नकारः तटस्थो भूत्वा किञ्चित् वदति, अग्रे श्वः पश्यामः। तटस्थो भूत्वा वदति एतादृश उदाहरणस्य लोके दर्शनमेव न, गङ्गीः देवदत्तेः इति लोके प्रयोग एव नास्ति। प्रयोगाभावात् एतादृशम् उदाहरणम् आनीय दीर्घग्रहणस्य प्रयोजनं नास्ति इति कथनं तु न समीचीनम् इति अग्रे शब्दरत्नकारः किञ्चित् तटस्थो भूत्वा वदति। न मनोरमाकारेण तु दीर्घग्रहणं प्रत्याख्या, अग्रे तु सर्वं पदं प्रत्याख्यायते अनेन। हल्ङ्याभ्यो हल्ङ्यापः सोः इत्येतावत् मात्रं सूत्रं भवतु इति वदति। सर्वं सु तीसि इति किमपि नापेक्षते, तीसि इति नापेक्षते, सु अपेक्षते, तीसि किमपि नापेक्षते इति सर्वं पदं हल्ङ्याभ्यः सोः हल्ङ्यापोः सोः इत्येव सूत्रयितुम् उचितम् इति वदति। अतः प्रथमहल् ग्रहणं मास्तु, महान् विचारः अस्ति। प्रथमहल् ग्रहणं मास्तु, द्वितीयहल् ग्रहणं मास्तु इति अन्यथा अन्यथा प्रतिपाद्य एतावत् मात्रं सूत्रस्वरूपं भवतु इति वदति। श्वः पश्यामः। तदेव तदेव वदति। तत् समापयामः। प्रत्याख्यानात् इति नाम प्रत्याख्यानं नाम प्रश्लेषं कृत्वा आ इति प्रश्लेषं कृत्वा प्रत्याख्यातं प्रत्याख्यानान् न कश्चित् दोषः इति मनोरमाकारेण उक्तं। तदेव अत्र तु समर्थयति, अग्रे किञ्चित् पुनः वदति। अत्र तु समर्थयति दीर्घग्रहणेन उपस्थितत्वात् ईकाररूप, यः अर्थः अस्माभिः उक्तः, दीर्घग्रहणेन उपस्थितत्वात् ईकाररूपस्य दीर्घस्य ग्रहणं। दीर्घग्रहणेनापि किं भवद्भिः साध्यते, ईकाररूपत्वम् आकाररूपत्वम् एव साध्यते खलु दीर्घग्रहणेन। तत्तु दीर्घग्रहणं विनापि प्रश्लेषेण साधयितुं शक्यते। एवं च प्रश्लेषेणैव तत्र निष्कौशाम्ब इत्यादि दोषे निवारिते पुनः दीर्घग्रहणं मास्तु इति अत्र समर्थनं किञ्चित् अत्र अस्मिन् पक्षे कृतम्। अग्रे तु एतादृशम् उदाहरणं गङ्गीः देवदत्तेः इत्यादीनाम् उदाहरणानां लोके प्रयोगाभावात् तदुदाहरणं प्रदर्श्य दीर्घग्रहणस्य ग्रहणे एवं दोषो जायते इति आरोपस्तु न समीचीनम् इति वदति। अवगम्यते वा न वा? तत्र भवति, परन्तु इदानीं समासे कृते आशङ्का। समासे कृते इदानीम् एकारे नियन्तत्वं स्थानीयभावेन आनीयते। दीर्घ अस्ति एव, दीर्घावस्था अस्ति एव, एवं च सुलोपः आपादितः। दीर्घग्रहणे कृतेपि सुलोपः आपादितः। अतः सुलोपेन दीर्घग्रहणेन किं प्रयोजनं? तत् प्रयोजनं नास्ति चेत् इदानीं प्रश्लेषं कृत्वा यदि वदामश्चेत् तत्र सुलोपोऽपि न भवति। यदर्थं दीर्घग्रहणं कृतं तत्रापि दोषो न भवति। कुत्र निष्कौशाम्ब इत्यादिषु दोषो न भवति। अत्रापि दोषः निवार्यते। यतोहि देवदत्ते इत्यत्र ईरूपत्वं यन्तत्वं नास्ति, गङ्गी इत्यत्र आरूपत्वम् आवन्तत्वं नास्ति। तत्तु स्थानीयभावेन आनीयते। अतः तस्य अनुपस्थितिः